गते चलचित्रे अहम् उक्तवान् मम काचित् चिन्ता अस्ति इति. का चिन्ता इति इदानीं वदामि. वयम् अनेके संस्कृतप्रियाः स्मः, संस्कृते सम्भाषणं कर्तुं प्रयतामः अपि. तर्हि मम एषा चिन्ता आसीत् किमर्थम् अस्माभिः संस्कृतप्रियैः यूट्यूब् इत्यत्र संस्कृतभाषायुक्ता धारा न सृजितव्या इति. किमर्थम् एतत् प्रथमं संस्कृतचलच्चित्रधारा इत्युक्ते सान्स्क्रिट् वीडियो चानल्स् अथवा प्लेलिस्ट्स् इति. मम एकं वीडियो चलच्चित्रधारा भवति, संस्कृतचलच्चित्रधारा भवति. अन्यः श्रीनिवासराघववर्यस्य अन्यः संस्कृतभाषी अस्ति सः, तस्यापि अन्या संस्कृतभाषाधारा भवति इति मन्यता. तर्हि एवं भवति चेत् ममापि मनोरञ्जनं भवति, युष्माकमपि मनोरञ्जनं भवति एव. किमर्थम् इति पृच्छतु. किमर्थम् इति इत्युक्ते अहं तत्र दोषान् करोमि, तस्मात् मनोरञ्जनं भवेत्. तद्विहाय अहं क्वचित् मर्कटसदृशं अस्मि एव. मम दर्शनेनैव मम सम्भाषणेन च भवद्भ्यः मनोरञ्जनः सिद्ध्यते प्रायः. एवं मनोरञ्जनं भवति. तद्विहाय मम अपि अभ्यासः भवति. कस्य अभ्यासः? संस्कृतसम्भाषणस्य अभ्यासः भवति. तथा एवं करोमि चेत् मम व्याकरणज्ञानसीमा अपि स्पष्टा भवति. कदाचित् अहं किमपि वक्तुं गच्छामि परन्तु दोषं करोमि, अहमेव जानामि ओ दोषः कृतः मया इति. परन्तु परिहारः कथं निवारितव्यं, शुद्धभाषा का इति चिन्तनमपि आगच्छति. तदर्थम् एतत् संस्कृतचलच्चित्रधारा सृजनम् उत्तम उपायः इति मम चिन्तनम्. तद्विहाय अन्यम् एतत् वर्तते, संस्कृतम् इति मृतभाषा इति वदन्ति केचन मूढाः. अहं तु उपयोजामि एव. मम पत्नी उपयोजयति, मम माता उपयोजयति, मम पिता उपयोजयति, सर्वमपि संस्कृतभारत्याः प्रभावेनैव. एवं सति तथापि अनेके मृतभाषा इति वदन्ति. यूट्यूब् मध्ये अस्माकम् अनेकानाम् एवं संस्कृतधारा, चलच्चित्रधारा अभविष्यत् चेत् ते एवं न वदेयुः खलु. भवतु, सः अपरः लाभः. इदानीं एवमुक्तम्, अग्रे किं वक्तव्यम् इति चिन्तयामि, तथा वीडियो स्थापयामि अपि. हा, इदानीं स्मृतं मया किं वक्तव्यम् अन्यम् इति. एवं वीडियो कृत्वा अप्लोड् करणं बहु कष्टकरं विषयम् इति भवन्तः चिन्तयन्ति किम्? नैव, अहमपि तथैव चिन्तयन् आसम्. परन्तु मम इदानीम् अभिप्रायः अस्ति, मतः अस्ति, तस्मिन् दोषः नास्ति इति मम वादः. एषः मतः, यदहं यूट्यूब् मध्ये स्थापयामि चलच्चित्रान्, तत्र मम अधिकप्रयत्नः नास्ति एव. किमर्थम् इति पृच्छतु, अहं वदामि किमर्थम् इत्युक्ते, किम् आवश्यकम् एतत् कर्तुं? किमपि न. अहं ह्यः किं कृतवान्, एतद् मम आण्ड्राय्ड् फोन् अस्ति. आम्, एतदेव मम आण्ड्राय्ड् फोन् अस्ति. एतत् तु बहु पुरातन फोन् अस्ति. जिण्डर् ब्रेड् इति आपरेटिङ्ग् सिस्टम् चलति. वर्जन् आण्ड्राय्ड् इत्यस्य वर्जन् अस्ति जिण्डर् ब्रेड् इति. तदुपयोगेनैव अहं चलच्चित्रं गृहीत्वा पिकासायां च यूट्यूब् मध्ये केवलं द्वित्रिवारं दमनेनैव कृतवान्. एवं कर्तुं साध्यं, बहु सुलभं, कष्टं नास्ति. तद्विहाय मम कार्यालयात् एतत् लेनोवो लेप्टाप् प्राप्ता. तत्र तु केवलं youtube.com गन्तव्यम्, अप्लोड् इति दमितव्यं,
तत् कृत्वा रेकॉर्ड फ्रॉम वेबकैम इति भवति कश्चन नुदनयोग्यः नुदनयोग्यः स्क्रीन अंश इत्युक्ते बटन भवति तस्य नोदनात् एवं रेकॉर्डिंग बहु सुलभम् अस्ति एव तर्हि किमर्थं न करणीयम् बहु सुलभम् अस्ति तद्विहाय अपरः विषयः अस्ति कथम इदानीं किमर्थं वीडियो एव करणीयं किमर्थं ब्लॉग न लिखितव्यं ब्लॉग लेखनम् अस्तु भवति एव संदेश लेखनम् अपि भवति एव मौखिक संभाषणम् अपि भवति एव परन्तु वीडियो ब्लॉगिंग अस्यापि इत्युक्ते चलचित्र संदेशाणां मुद्रणस्यापि पात्र वर्तते पूर्वं अन्तर्जालसम्पर्कः बहु मन्दगत्या आसीत् इदानीं तथा नास्ति इदानीं बहु वेगेनैव अपलोड डाउनलोड सर्वमपि कर्तुं शक्नुमः सर्वेषामपि अनलिमिटेड बैंडविड्थ अस्ति अनेकानां बहु जनानां तथा भवान् पश्यतु क्रमेण कथं गतं कालम् इति प्रथमं तु एकं जनाः ब्लॉग लिखन्तः आसन् अहं कदाचित् पठन् आसम् आम् मया ब्लॉग पठितव्यम् इति मनसि कदाचित् आगच्छति चेत् अहं गत्वा संस्कृते किं ब्लॉग अस्ति ओ श्री अभयङ्करवर्यस्य बहु उत्तमं संस्कृत ब्लॉग वर्तते तद्विहाय ओ तत्र गत्वा पठितव्यं वासवर्यस्य अपि ब्लॉग वर्तते तदपि गत्वा पठितव्यं परं तु पठनं किञ्चित् शान्तिः भवति खलु श्रवणमपि भवितव्यम् आम् नरेशवर्यस्य एतत् ध्वनिमुद्रिकाधारः अस्ति इत्युक्ते आडियो पाड्कास्ट् अस्ति इति कृत्वा अहं शृण्वन् आसम् परन्तु तदपि इदानीं वृद्धम् अस्ति अन्ये चालयेयुः उत्तमं स एव चालयेत् अहं न जानामि परन्तु पश्यतु प्रथमं केवलं लेखनमासीत् किञ्चित् न्यूनमेव बेण्ड्विड्त् आवश्यकं तस्मै तत्कार्याय तदनन्तरम् आडियो पाड्कास्ट् कुर्वाणः आसन् जनाः अन्ते इदानीं बेण्ड्विड्त् कष्टः नास्ति तावत् अतः वीडियो पाड्कास्ट् एव कर्तुं शक्नुमः केवलं द्वित्रि बटन् दमनमेव तत्र कार्यः अन्यं सर्वं मनोरञ्जनमेव खलु तथा भाषाभ्यासः यथा उक्तं भाषाप्रचारः अपि तथा मनोरञ्जनम् इव अहम् उक्तवान् भवतु धन्यवादः शुभरात्रिः